शिवाय शुभोदयम् अहम् अनघा अस्मि चतुर्थकक्षायां पठामि अद्य अहम् एका कथा कथितुम् इच्छामि कथयः नाम विशालः वटवृक्षः एकः विशालः वटवृक्षः आसीत् वटवृक्षे वानरस्य काकस्य शुकस्य च वासः आसीत् वटस्य कोडरे सर्पः अभिनिवसति स्म तत्र एव कडः अपि आसीत् कडे तीर्थयात्रिणः पुण्यार्थं भोज्यं स्थापयन्ति स्म भोजपदार्थः सर्पस्य कृते अनुकूलः नासीत् तदापि सर्पः भोजनस्य पार्श्वे भ्रमति स्म अतः काकः शुकः वानरः तत् भोजनं न खादितुं पारयन्ति स्म वानरः चतुरः आसीत् सः कडं नीत्वा दूरं गतवान् तत्र एव पक्षिणः अपि आगतवन्तः यात्रिणः कडे भोजनं स्थापितवन्तः सर्वे निर्भयतापूर्वकं भोजनं कृतवन्तः सर्पः वञ्चितः अभवत् धन्यवादः शुभदिनाशंसाः पुनर्मिलामः।